जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 20 श्लोक नंबर 1। अथ विंशः सर्गः। सतां परिवृतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत् रावणः। मां दृष्ट्वा नागनासोरु गुहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि। कामये त्वां विशालाक्षि बहुमन्यस्व मां प्रिये। सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे। नेह किञ्चिन्मनुष्या वा राक्षसाः कामरूपिणः। व्यपसर्पतु ते सीते भयं मत्तः समुत्थितम्। स्वधर्मो रक्षसां भीरु सर्वदैव न संशयः। गमनं वा परस्त्रीणां हरणं सम्प्रमथ्य वा। एवं चैव मकामां त्वां न च स्पृक्ष्यामि मैथिली। कामं कामशरीरे मे यथा कामं प्रवर्तताम्। देवि नेह भयं कार्यं मयि विश्वसि हि प्रिये। प्रणयस्व च तत्त्वेन मयिवम्भुः शोकलालसा। एकवेणी अधःशय्या ध्यानं मलिनमम्बरम्। अस्थानेऽप्युपवासश्च नैतान्यौपयिकानि ते। विचित्राणि च माल्यानि चन्दनान्यगुरूणि च। विविधानि च वासांसि दिव्यान्याभरणानि च। महार्हाणि च पानानि शयनान्यासनानि च। गीतं नृत्यं च वाद्यं च लभमां प्राप्य मैथिली। स्त्रीरत्नमसि मयिवम्भुः कुरु गात्रेषु भूषणम्। मां प्राप्य हि कथं वा स्यास्त्वमनर्हासु विग्रहे। इदं ते चारु सञ्जातं यौवनं ह्यति वर्तते। यदतीतं पुनर्नैति स्तोत्रस्विनामिव। त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वकृत्। न हि रूपोपमा ह्यन्या तवास्ति शुभदर्शने। त्वां समासाद्य वैदेही रूपयौवनशालिनीं। कः पुनर्नातिवर्तेत साक्षादपि पितामहः। यद्यत् पश्यामि ते गात्रं शीतांशुसदृशानने। तस्मिंस्तस्मिन् पृथुश्रोणी चक्षुर्मम निबध्यते। भव मैथिलि भार्या मे मोहमेतं विसर्जय। बह्वीनामुत्तमस्त्रीणां ममाग्रमहिषी भव। लोकेभ्यो यानि रत्नानि सम्प्रमथ्याहृतानि मे। तानि ते भीरु सर्वाणि राज्यं चैव ददामि ते। विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी। नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत्। पश्य मे सुमहद्वीर्यमप्रतिद्वन्द्वमाहवे। असकृत्संयुगे भग्ना मया विमृदितध्वजाः। अशक्ताः प्रत्यनीकेषु स्थातुं मम सुरासुराः। इच्छ मां क्रियतामद्य प्रतिकर्म तवोत्तमम्। सुप्रभान्यवसज्जन्तां तवाङ्गे भूषणानि हि
साधु पश्यामि ते रूपं सुयुक्तं प्रतिकर्मणा प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुङ्क्ष्व भोगान् यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च ललस्व मयि विश्रद्धा धृष्टमाज्ञापयस्व च मत्प्रसादाल्ललन्त्याश्च ललतां बान्धवस्तव ऋद्धिं ममानुपश्यत्वं श्रियं भद्रे यशस्विनी किं करिष्यसि रामेण सुभगे चिरवासिना निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः व्रतिस्थण्डिलशायी च शङ्के जीवति वा न वा न हि वैदेही रामस्त्वां द्रष्टुं वाप्युपलभ्यते पुरो बलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुः कीर्तिमिन्द्रहस्तागतामिव चारुस्मिते चारुदति चारुनेत्रे विलासिनी मनोहरसि मे भीरो सुपर्णः पन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावत्यो मम सर्वासामैश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरस्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणे शुभ्रो रत्नानि च धनानि च तानि लोकांश्च शुश्रोणि मया भुङ्क्ष्व यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसापि वा पिब विहर रमस्व भुङ्क्ष्व भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि लललने यथा सुखं त्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 20 सर्गः। जानकीकान्तस्मरणं जय जय राम राम।